श्रीमद्गीता भाष्ये षष्ठः आत्मसंयमयोगः तत्र 38 श्लोकः। कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। पुनरपि स्वीय प्रश्नस्यैव अभिप्रायं स्पष्टयति। हे महाबाहो इति संबोधनं कृत्वा वक्ति। यद्यपि श्रद्धया उपेतः चलितमानसः योगात् चलितमानसः योगसंसिद्धिं न प्राप्नोति तर्हि कां गतिं गच्छति। काश्चन गतयः अस्मत्कृते एव अवगताः वर्तन्ते इति मनसि विचिन्त्य स्वयमेव वक्ति। अत्र उभयविभ्रष्टः अयं छिन्नाभ्रमिव कच्चित् न नश्यति यथा मेघशकलः पूर्वस्मात् महतो मेघात् छिन्नः परं महान्तं मेघम् अप्राप्य मध्ये विनष्टो भवति तथा एव कच्चित् न नश्यति। कथमुभयविभ्रष्टता अप्रतिष्ठो विमूढो ब्रह्मणः पथि इति यथावस्थितं स्वर्गादि साधनभूतं कर्म फलाभिसन्धिरहितस्य तस्य पुरुषस्य स्वफलसाधनत्वेन प्रतिष्ठा न भवति इति अप्रतिष्ठः प्रक्रान्ते ब्रह्मणः पथि विमूढः तस्मात् पथः प्रच्युतः। अतः उभयविभ्रष्टता किम्? अयं नश्यति एव उत न नश्यति? ब्रह्मणः पथि विमूढः। हे महाबाहो, सः ब्रह्मणः पथि विमूढः श्रद्धया उपेतः योगात् आयतिः चलितमानसः अभूत् खलु। अतः ब्रह्मणः पथि विमूढः भवति। ब्रह्मणः परमपुरुषस्य मार्गे अध्यात्ममार्गे विमूढः भवति, आश्रयरहितः भवति, न प्राप्नोति। एषः आश्रयरहितः विमूढः छिन्नाभ्रमिव कच्चित्। छिन्नाभ्रमिव इति चेत् अभ्रः नाम मेघः। छिन्नः अभ्रः छिन्नाभ्रः। मेघः एव विभिन्नो भवति। कदा? वातवेगस्य कारणेन कदाचित् पृथक् भवति इत्यर्थः। एक मेघ से अलग हो गया, दूसरे मेघ से उसको संबंध नहीं मिला तो वो वहाँ ही नष्ट हो जाएगा। एवं येषः उपासनं प्राप्तुं गतः, भगवतः उपासनं कर्तुं गतः कुर्वाणः अपि आसीत्, किमपि कारणान्तरेण साधनविभ्रष्टता आगता, योगात् चलितमानसः अभूत्। एवं सः नष्टो भवति वा? यथा
अभ्रः नष्टो भवति, मेघः नष्टो भवति, तथा एषः उपायान्तर संस्पर्शरहितः नष्टो भवति उत एवमेव वितिष्ठते। किं भवति तस्य गतिः, तस्य गतिः का इति तस्य प्रश्नस्य अभिप्रायं पुनः स्पष्टयति। उभयविभ्रष्टः, लौकिकमार्गोऽपि नास्ति, अध्यात्ममार्गोऽपि नास्ति। लौकिकमार्गं पूर्णरूपेण वैराग्येण परित्यज्य योग अभ्यासेन अत्र निरतः अभूत्। क्वचित् किमपि कारणान्तरेण मनः चलितम् अभूत्। तस्मात् चलितमानसः किं भ्रष्टः नष्टो भवति। यथा छिन्नमेघः नष्टो भवति तथा एषः उपासनाच्छिन्नः नष्टो भवति। अथवा एवमेव नित्यः शाश्वतः अग्रे वितिष्ठते। किं भवति तदीया स्थितिः इति स्वस्य अभिप्रायं प्रश्नस्य जिज्ञासायाः भावं स्पष्टयति अर्जुनः। तत्र भाष्यं पश्यन्तु। उभयविभ्रष्टः अयं छिन्नाभ्रमिव कच्चित् न नश्यति। उभयविभ्रष्टः, लौकिकमपि नास्ति, अध्यात्मोऽपि नास्ति, अध्यात्ममार्गः अपि नास्ति, तर्हि विनष्टः भवति, न नश्यति किम्? यथा मेघशकलः पूर्वस्मात् महतो मेघात् छिन्नः। पूर्वं महान् मेघः आसीत्, तस्मात् छिन्नः मेघः वायुवेगस्य कारणेन, किमपि कारणान्तरेण, अथवा मध्ये कश्चन पर्वतादीनां वा अन्यस्य वा किञ्चित् आघातः अभूत्, तेन भ्रष्टः अभूत्, मेघः छिन्नः। परं मेघां महान्तं मेघमप्राप्य मध्ये विनष्टो भवति। अन्यदपि महान्तं मेघं न प्राप्नोति, मध्ये एव विनष्टो भवति सः। तो इसलिए कहीं कहीं थोड़ा बारिश वहाँ पर डाल के वो चला जाता है, कुछ काम का नहीं होता है। महामेघाः आयन्ति चेत् पूर्णवर्षः भवति, महामेघाः नायान्ति, किमपि वायुवेगस्य कारणेन ते अन्यत्र गच्छन्ति। केचन एव अल्पाः अत्र तस्मात् विनष्टाः अत्र भवन्ति। तेन किं भवति? किञ्चिदेव वर्षः भवति तत्र, तेन कोऽपि लाभः नास्ति। न शैत्यं भवति, न सस्यसमृद्धिः भवति, न जलसञ्चयः भवति, यतोहि अल्पमेघः। ज्ञायते? अतः स्पष्टयति। एवं मध्ये विनष्टो अप्राप्य मध्ये विनष्टो भवति यथा मेघं, तथा एव कच्चित् न नश्यति, कुत्रचित् तत्रैव सः नष्टो न भवति। कथमुभयविभ्रष्टता? उभयमपि नास्ति, लौकिकमपि नास्ति, अध्यात्मोऽपि नास्ति। एवं चेत् उभयतः अपि सः भ्रष्टः खलु भवति। किम् उभयविभ्रष्टता न भवति इति कृष्णं पृच्छति खलु सः। अप्रतिष्ठो विमूढो ब्रह्मणः पथि। ब्रह्मणः प्रति सः सम्यक् प्रतिष्ठितः नाभूत्, कुतः योगाचरितमानसः। अप्रतिष्ठः विमूढः ब्रह्मणः पथि। ब्रह्मणः पथि विशेषेण मूढः। अस्माकीना एव स्थितिः। वयम् एकरीत्या उभयविभ्रष्टाः, तत्रापि न अत्रापि न। अत्र पूर्णश्रद्धा नास्ति, तस्मात् एतस्मिन् मार्गे आगताः अत्र स्थिराः अपि न भवामः। वारं वारं मनः तत्र आकर्षति, भ्रष्टाः एव खलु भवामः। न उपासनेन ब्रह्मसाक्षात्कारः, नापि लौकिकवृत्त्या लौकिकसुखादिभोगः, तदपि नास्ति। यतोहि तत्र दोषः दृष्टः।
तस्मादितः आगतः अनुष्ठानमपि करोति, उपासनमपि करोति, इन्द्रियनिग्रहादिकमपि करोति, परन्तु किमपि कारणान्तरेण योगात् चलितमानसः सः तस्य कृते किम् उभयविभ्रष्टता नास्ति? अप्रतिष्ठो विमूढः ब्रह्मणः पति यथावस्थितं स्वर्गादिसाधनभूतं कर्म, पश्यन्तु तत् कर्मापि करोति, स्वर्गादिसाधनभूतं कर्म तत् भगवदाराधनरूपम् अकरोत्, फलाभिसन्धिरहितं करोत्, अतः तदपि नास्ति। नित्यनैमित्तिकप्रायश्चित्तादिकं कर्मादिकं करोति, परन्तु तत्र ज्ञान अवलेहः आगतः, ज्ञानयोगः आगतः, ज्ञानेन परिशुद्धिः। किं ज्ञानम्? अकर्तृत्वानुसन्धानं, फलाभिसन्धिराहित्यम्, आराधनरूपं कर्म करोति। एवं करोति इति कृत्वा स्वर्गादिफलमपि न, अत्र उपासनेन विभ्रष्टः योगाच्चलितमानसः एतदपि न। अतः यथावस्थितं स्वर्गादिसाधनभूतं कर्म फलाभिसन्धिरहितस्य अस्य पुरुषस्य स्वफलसाधनत्वेन प्रतिष्ठा न भवति। स्वफलं तु उपासनं, परमपुरुषसाक्षात्कारः, तत्तु न। अतः तदपि साधनत्वेन, स्वफलसाधनत्वेन प्रतिष्ठा न भवति इति अप्रतिष्ठः तत्रापि स्थितः न, अत्रापि स्थितः न। अतः प्रक्रान्ते ब्रह्मणः पथि विमूढः तत्र प्रतिष्ठितो नास्ति, यतोहि तत्र फलाभिसन्धिरहितम् आराधनरूपमनुतिष्ठति। अत्र भवति वा न वा मूढः अभवत्। किमर्थं योगाचरितवान् सः? ब्रह्मणः पथि विमूढः तत्र अप्रतिष्ठः, तर्हि उभयविभ्रष्टो न भवति किम्? यथा छिन्नाभ्रः भ्रष्टः भवति, नष्टः भवति, तथा एषः किं नष्टः न। अतः उभयभ्रष्टता किम्? अयं नश्यति एव उत न नश्यति? तर्हि अयं योगाच्चलितमानसः नश्यत्येव उताहो न नश्यति? तत्र किं भवेत् इति स्वस्य प्रश्नस्य भावः एषः इति स्पष्टयति। हम भी कभी कभी प्रश्न पूछते हैं तो हमारा भाव उनको अच्छी तरह से नहीं आया तो ऐसा करके थोड़ा व्याख्यान करते हैं उसका। हाँ, प्रश्ननो मारू भाव आ छे एवं एवं कच्चिन्नोभय विभ्रष्टः छिन्नाभ्रमिव इति छिन्नाभ्ररूप दृष्टान्तमपि उपादाय मम प्रश्नस्य जिज्ञासायाः अयम् अभिप्रायः इति अर्जुनः स्पष्टयति। किमेतस्य कृते उभयविभ्रष्टता न भवति? अयं न नश्यति, नाम नश्यति उत न? एतत् तत्र न नश्यति किम् इत्येव अभिप्रायः। अयं नश्यत्येव उत न नश्यति? कच्चिन्नो भयविभ्रष्टश्चिन्नाभ्रमिव पश्यति, छिन्नाभ्रमिव नश्यति, अप्रतिष्ठो महाबाहो मूढो ब्रह्मणः पथि। अग्रे ऊनचत्वारिंशः श्लोकः। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः, तदन्यः संशयस्यास्य छेत्रा न ह्युपपद्यते। उपसंहारं करोति प्रश्नस्य। एषः मम संशयः।
एतत् मे संशयं हे कृष्ण, एतत् मे संशयं त्वम् अशेषतः छेत्तुमर्हसि। मुझे फिर प्रश्न नहीं आना चाहिए, वैसा उस प्रश्न का समाधान करने के लिए आप ही समर्थ हो। त्वदन्यः नहीं उपपद्यते अस्य संशयस्य छेत्ता। इस संशय का छेद करने वाले, समाधान देने वाले, पूर्ण रूप में समाधान देने वाले जरा भी वहां बाकी नहीं रह जाए प्रश्न, वैसा समाधान देने वाले आप ही होंगे। दूसरे कोई दे सकते हैं, परंतु उस समाधान में थोड़ा प्रश्न वैसा ही रह जाता है। भवताम भवदपेक्षया अन्यः कोऽपि छेत्ता अस्मत्कृते न उपपद्यते ही इति प्रसिद्धौ। हाँ, आप ही इस प्रश्न का समाधान करने में माहिर है, ऐसा तो पूरा जगत जानता है। आपके समान दूसरे कोई नहीं है। तो समाधान देने वालों का स्तुति भी हो गया, महात्म्य भी बता दिया, और अपना महात्म्य बताने से स्वयं तो खुश हो जाते हैं। और स्तुति माने गुणिनिष्ठ गुणाभिधान, जिसमें जो गुण है उसको हम बोलते हैं, उसको ही स्तुति कहलाता है। तो रहने वाला गुण बोलने से अत्यंत संतुष्ट हो जाते हैं। हमारे में है ही नहीं, वैसा कुछ कुछ बोलेंगे तो हमें भी लगता है, मन में ही मालूम होता है हमारे में कुछ है ही नहीं। हाँ तो के છે, તો એમને પણ ખબર છે મારામાં આ ગુણ નથી, તો પણ કે આમાં થોડુંક તો હોય, ऐसा तो मन में आ ही जाता है। परंतु भगवान में, कृष्ण में रहने वाला गुण को जब ये बोलते हैं तब तो संतुष्ट हो जाते हैं। और आचार्य कृष्णः अत्र गीताचार्यः गुरुं प्रत्यक्षे स्तुतिः स्तुतिं कुर्यात्। गुरोः स्तुति कभी भी अंदर नहीं करना है, बाहर करना है। प्रत्यक्षे गुरवस्तुत्याः परोक्षे मित्रबान्धवाः, ऐसा आता है। तो गीताचार्य है, इसलिए सामने बोलते हैं, और रहने वाला गुण है। त्वदन्यः एतादृशस्य संशयस्य छेत्ता अन्यः अस्मत्कृते न उपपद्यते ही, नहीं मिलते हैं, ये तो प्रसिद्ध है, ही इति प्रसिद्ध हो, न ह्युपपद्यते, ऐसा ही ना। तत्र भाष्यं तत् येनं संशयम् अशेषतः छेत्तुमर्हसि। इस संशय को त्वं ही, तू ही, आप ही अशेषतः, जरा भी शेष नहीं रह जाए वैसा, हाँ, स्वतः प्रत्यक्षेण युगपत् सर्वं सर्वदा स्वत एव पश्यतः त्वत्तः। आप में क्या सामर्थ्य है, माने आप में तो सर्वज्ञता है। आप ही सब कुछ प्रत्यक्ष से देख पाएंगे। अतः स्पष्टयति स्वतः प्रत्यक्षेण युगपत् सर्वं। मैं भी प्रत्यक्ष से देख सकता हूँ, परंतु मैं यहाँ पर प्रत्यक्ष में देखूँ तो वहाँ नहीं देख पाऊंगा। भवान् तु सर्वत्र विद्यमानं सर्वं युगपत् प्रत्यक्षेण द्रष्टुं शक्नोति। अतएव त्वं
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। आपके लिए हजारों हाथ है, हजारों आंखों है, हजारों सिर है। सर्वं सर्वदा सर्वत्र पश्यति। अतः आपके लिए ये सामर्थ्य है। अतः युगपत् सर्वं सर्वदा स्वतएव। वो दर्शन करने का भी क्या है, वो आपका स्वभाव है। मैं बोलूं या नहीं बोलूं, आपको वो विषय ज्ञान में आ ही जाता है। मुझे कुछ देखना है तो इनको मेरा मन का प्रेरणा से मैं मेरा आंखों खोलूं तो मैं यहाँ देख पाऊंगा। उनको ऐसा नहीं, संपूर्णं स्वकीयं रूपमेव विश्वम्, अतः स्वतः एव सर्वं पश्यति, स्वभावतः एव। अतः त्वत्तादृशः सर्वज्ञः कोऽपि न भवितुमर्हति। अहमपि मदीयं नाम किञ्चिदधिकं जानामि इति कृत्वा सर्वज्ञभट्टः इति स्थापयितुं शक्नोमि। बहुत शास्त्रों का अध्ययन किया है, वो किया है, ये देखा है, ये करेंगे, हो सकता है, परंतु स्वतः सर्वं सर्वदा प्रत्यक्षेण अवगच्छति इत्याकारकः भावः अस्मत्कृते भवत्सदृशः न भवितुमेव अर्हति। अतः त्वं सर्वज्ञः, त्वदीयं सर्वज्ञत्वं नान्यस्मिन् कस्मिन्नपि भवितुमर्हति। अतः सर्वं स्वत एव पश्यतः तव त्वत्तः एव इदं समाधानं भवेत्। त्वत्तः अन्यः न कोऽपि उपलभ्यते। संशयस्य अस्य छेत्ता, संशयस्य अस्य नाशकः, संशयस्य अस्य समाधानप्रदाता इत्यर्थः। संशयछेदकः इति चेत् समाधानप्रदाता, संशय निवारकः। नहीं अन्यः उपपद्यते, कोई भी नहीं प्राप्त होके। अतः त्वमेव मम एतस्य प्रश्नस्य समाधानं दर्शय इति पृच्छति। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। हे पार्थ इति संबोधनम्। हे पार्थ, इह अमुत्र च तस्य विनाशः न विद्यते। कस्य? योगाच्चलितमानसः यः वर्तते तस्य नाशः न विद्यते, क्योंकि उन्होंने इतना मेहनत किया है। यतोहि तेन उपासनं कृतं, वैराग्यम् अभ्यस्तं, वैराग्येन वृत्तिः निर्व्यूढा, उपासनस्य अभ्यासः कृतः। नाम पुनः पुनः अनुसंशीलनं कृतम्, आरम्भं संशीलनं कृतम्। किं तत् व्यर्थं स्यात्? आज किया हुआ नित्य नैमित्तिक प्रायश्चित्त उपासनादिकम सर्वम क्या नष्ट हो जाता है?
जितना किया उतना रहता ही है। श्रद्धा नहीं है, वैसा ही किया तो भी वो काम का है, क्योंकि अगले कर्म में अश्रद्धया कृतं कर्म श्रद्धा उत्पादित। हमारे बाल्य में वही ना, संध्या तो कर नहीं सकते थे, करने को बोले तो भी बोर लगता था, डर से करते थे, करते करते ऐसा इनकलकेट हो गया, उसके बिना रह नहीं पाते। उस समय में जो श्रद्धा के बिना किया वो भी काम का है। किस काम का? अगले दिनों में श्रद्धा से करने के लिए वो काम का है ना। तो श्रद्धया उपेतः करोति चेत् किं तत् नष्टा नाशाय भवति। अतः स्पष्टयति योगाच्चलितमानसः यः वर्तते तस्य नाशः न विद्यते। इह अपि नाशः नास्ति, अमुत्र अपि नाशः नास्ति। तस्य विनाशः इह अमुत्र च न वर्तते। इह अपि न नाशः, अमुत्र अपि नाशः न। क्यों? तो जनरल न्याय है। हे ताता, कल्याणकृत कश्चित् दुर्गतिं नहीं गच्छति। जिन्होंने मंगल कार्य किया वो नाश होगा क्या? कभी भी नहीं। और मंगलकृत दुर्गतिमपि न गच्छति, नाम सद्गतिमेव प्राप्नोति। नाम योगाच्चलितमानसः नष्टो न भवति। क्यों? अनेन योगः कृतः। अतः कः योगः? कर्मयोगः, ज्ञानयोगः, सर्वोऽपि कृतः। नित्यनैमित्तिक प्रायश्चित्तादिकं निखिलमपि अनुष्ठितं, तदपि ज्ञानाकारेण अनुष्ठितं, फलाभिसन्धिरहितम् अनुष्ठितं, अकर्तृत्व अनुसंधान पूर्वकं भगवद आराधन रूपम अनुष्ठितम्। अतः सह कर्मयोगः विनष्टः न भवति। भगवद उपासनं तु सर्वथा न भवति। यद्यपि योगाच्चलितमानसः कल्याणकृते सः न विनष्टो भवति। हे ताता, विनष्टो न भवति। आर्य इत्यर्थः। श्रद्धया योगे प्रक्रान्तस्य तस्मात् प्रच्युतस्य। श्रद्धया योगे प्रक्रान्तः, तस्मात् किमपि योगचलितमानसः अतः प्रच्युतः। इह च अमुत्र च विनाशः तस्य न विद्यते। यहाँ भी नाश नहीं है, ऊपर भी नहीं है। अमुष्मिन् लोके भी नास्ति नाशः। प्राकृत स्वर्गादि भोग अनुभवे ब्रह्मानुभवे च अभिलषित अनवाप्ति रूपः प्रत्यवायाख्यः अनिष्टावाप्ति रूपश्च विनाशः न विद्यते। ब्रह्मानुभव प्राकृत स्वर्गादि अनुभवेपि विनाशः नास्ति, प्रत्यवायाख्यः नास्ति, अभिलषित अनवाप्ति रूपः नास्ति, ब्रह्मानुभवेपि अनिष्टः नास्ति। ब्रह्मानुभवेपि विनाशः नास्ति। सः भविष्यति इत्यर्थः। कथं? तत्कृते नहि कल्याणकृत कश्चित् दुर्गतिं गच्छति। नहीं निरतिशय कल्याण रूप योगकृत। कल्याणकृत चेत्
कर्मणः अनुष्ठाता मंगलानुष्ठाता इत्यर्थः। कल्याणं नाम मंगलं, तदपि मंगलं सामान्य मंगलं नास्ति, निरतिशय मंगलम्। अन्यस्मात् कस्माच्चित् सातिशयं मंगलं भवेत्, अस्मात् तु निरतिशयं मंगलं वर्तते। अतः निरतिशय मंगल रूप कर्म यः अनुतिष्ठति तत्कृते दोषः नास्ति, दुर्गतिः नास्ति। तत्कृते नहीं निरतिशय कल्याण रूप योग कृते कश्चित् कालत्रयेपि दुर्गतिं गच्छति। कभी भी उसके लिए दुर्गति नहीं है, न पूर्वं न इदानीं नापि आगामी दिनेषु। न ही कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। इसलिए अच्छा काम किया तो कहीं फल देगा ही देगा। इसलिए कल्याणकृतः भवेम, कल्याणकर्तारः भवेम, मंगलकार्यकर्तारः भवेम। ये कैसे होगा? है? एतत् कथं भविष्यति इत्यत्राह। जो किया उसके लिए तो फल ले ही लेगा। किं करोति? पुण्यकृतं लोकं प्राप्नोति। फलाभिसन्ध्या कृतं चेत् तदनुगुणत्वेन रूपेण तत्फलभोगार्थं तत् पुण्यलोकादिकम् अवाप्नोति। अतः स्पष्टयति प्राप्य तत्र प्राप्य पुण्यकृतां लोकान् शाश्वती समाः सुखीनां श्रीमताङ्गेः योगभ्रष्टो विजायते। पुण्यकृतां लोकान् प्राप्य, पुण्य कार्य किया है, कर्मानुष्ठान भी किया है, उपासनमपि कृतम्, योगाच्चलितमानसः यल्लोकम् अवाप्यते चेत् चलितमानसः योऽस्ति तदीय मनस्सङ्कल्पादिकं पूर्णं भवति, तत्तादृशं लोकं प्राप्नोति। तादृशलोकादिकं प्राप्य प्राप्य पुण्यकृतां लोकां तत्र शाश्वतीः समाः उषित्वा वासं कृत्वा, शाश्वतीः समाः, समाः नाम संवत्सरः, शाश्वतीः समाः शाश्वतरूपेण नित्यवासं कृत्वा इत्यर्थः। शाश्वतरूपेण अधिककालं यावत्पर्यन्तं तत् सुखादिकम् उपभोक्तव्यं तावत्कालम् उषित्वा इत्यर्थः। पूर्वजन्मनि कृत कर्मणः फलरूपेण यस्मिन् गेहे योगादिकं चलति तद् गृहे अवशिष्ट योग अनुष्ठानार्थं चलितमानसः भूत्वा जनिं प्राप्नोति। योगाच्चलितमानसः सः योगभ्रष्टः श्रीमताङ्गेः
अवतरति प्राप्तो भवति। देखिए, पुण्यकृत पुण्य काम जो किया उसका फल रूप में जो लोक प्राप्त होगा उसको प्राप्त करके इत्यर्थ। देखिए भाष्य, यज्जातीय भोग अभिकांक्षया योगात् प्रच्युतः। योग में है चलित मानसः भूत, श्रद्धया उपेतः, परंतु कोई भी एक सुख का कारण से उसमें मनस चंचल हो गए, योगात् भ्रष्टः भूत। खलु योग भ्रष्टः योग कुले जायते तदेव वदति। योग भ्रष्टः योग कुले नाम अध्यात्म कुले जायते। अध्यात्म जनाः यत्र वर्तन्ते तत्कुले तत्समाजे तद्ग्रामे तन्नगरे तद् आश्रमे जायते। अनुष्ठान योग्य स्थले स्पष्टयति। स्पष्टं यज्जातीय अभिकांक्षया योगात् प्रच्युतः अयम् अतिपुण्यकृतां प्राप्यान् लोकान् प्राप्य तज्जातीयान् अतिकल्याणभोगान् ज्ञानोपाय योग माहात्म्यात् एव भुञ्जानः। पुण्यकृतलोकं प्राप्नोति, तत्र भोगं प्राप्नोति, तदर्थं यावत्कालं उषितव्यं तत्रैव निवसति। ज्ञानोपायेन ज्ञानोपाय योग माहात्म्यात् माहात्म्यादेव भुञ्जानः। ज्ञानोपाय योग माहात्म्यादेव, यतोहि एतस्य कृते ज्ञानं प्राप्तं, ज्ञान उपाय संबंधोपि अस्ति। ज्ञानं प्राप्तं यः उपायः प्रोक्तः वैराग्यम् एवं अभ्यासः तत्सम्बन्धेनैव उपाययोगेनैव इत्यर्थः। तादृश उपाययोग माहात्म्यादेव भुञ्जानः, भोगं भुञ्जानः। यद्भोक्तव्यमित्युक्तं उपभुञ्जानः इत्यर्थः। तदुपभुञ्जानः अप्रतिष्ठः प्रतिष्ठितः न भवति। पश्यन्तु, फलाभिसन्धिरहितस्य अस्य पुरुषस्य स्वफलसाधनत्वेन प्रतिष्ठा न भवति इति पूर्वम् उक्तं खलु। अतः इदानीं वक्ति ज्ञानोपयोग माहात्म्यात् भुञ्जानः यावत् तद्भोगतृष्णावसानं, तद्भोगस्य तृष्णा तृषा दाहः तदवसानपर्यन्तं नाम तस्य नाशपर्यन्तं तृष्णा शान्तिपर्यन्तम् इत्यर्थः। तृष्णा शान्तिपर्यन्तं तद्भोगं करोति। भोगं कृत्वा योगभ्रष्टः विजायते। तन्माहात्म्यात् भुञ्जानः यावत् तद्भोगदृष्टावसानं शाश्वती हि समाः उषित्वा तस्मिन् भोगे वितृष्णः। तस्मिन् भोगे वितृष्णः, तस्मिन् भोगे तृषा रहितः भूत्वा विगतः तृष्णा यस्मात् सः वितृष्णः।
दाहरहितो भूत्वा तस्माद् वितृष्णः शुचीनां श्रीमतां गोहि शुद्धानां पवित्राणां श्रीमतां श्रियायुतानां श्रिया नाम ऐश्वर्यं भगवदैश्वर्यं भगवत् आराधनरूपमैश्वर्यं तज्जुष्टानां गृहे शुचीनां श्रीमतां गेहे योगोपक्रमयोग्ये गृहे इत्यर्थः यस्मिन् गृहे अभिजातः भवति चेत् प्राप्तः भवति चेत् योगादिकं सम्भवति तादृशे कुले योगोपक्रमे भ्रष्टः सः योगमाहात्म्यात् जायते अध्यात्ममार्गस्य यो मार्गः आसीत् तन्माहात्म्यादेव तदनुकूले गृहे एव जायते यथा कथमपि तादृशमेव जन्म प्राप्नोति योगभ्रष्टः अतः योगभ्रष्टोऽभिजायते इत्युक्तं प्राप्य पुण्यकृतां लोकान् मुषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते। एतन्मे अथवा योगिनामेव